शिवपञ्चाक्षरनक्षत्रमालास्तोत्रम् श्रीमदात्मने गुणैकसिन्धवे नमः शिवाय धामलेशधूतकोकबन्धवे नमः शिवाय नामशेषिता नमद्भवान्धवे नमः शिवाय पामरेतरप्रधानबन्धवे नमः शिवाय कालभीतविप्रबालपालते नमः शिवाय शूलभिन्नदुष्टदक्षफालते नमः शिवाय मूलकारणाय कालकालते नमः शिवाय पालयाधुना दयालवाल ते नमः शिवाय इष्टवस्तु मुख्यदानहेतवे नमः शिवाय दुष्टदैत्यवंशधूमकेतवे नमः शिवाय सृष्टिरक्षणाय धर्मसेतवे नमः शिवाय अष्टमूर्तये वृषेन्द्रकेतवे नमः शिवाय आपदद्रिभेदटङ्कहस्तते नमः शिवाय दिव्यसिन्धुमस्तते नमः शिवाय पापदारिणे लसन्नमस्तते नमः शिवाय शापदोषखण्डनप्रशस्तते नमः शिवाया व्योमकेशदिव्यभव्यरूपते नमः शिवाय हेममेदिनीधरेन्द्रचापते नमः शिवाय नाम मात्रदग्धसर्वपापते नमः शिवाय कामनैकतान हृद्दुरापते नमः शिवाय ब्रह्ममस्तकाबलिनिबद्धते नमः शिवाय जिह्मगेन्द्रकुण्डलप्रसिद्धते नमः शिवाय ब्रह्मणे प्रणीतवेदपद्धते नमः शिवाय जिह्मकालदेहदत्तपद्धते नमः शिवाय कामनाशनाय शुद्धकर्मणे नमः शिवाय सामगानजायमानशर्मणे नमः शिवाय हेमकान्तिचाकचक्यवर्मणे नमः शिवाय सामजासुराङ्गलब्धचर्मणे नमः शिवाय जन्म मृत्युघोरदुःखहारिणे नमः शिवाय जिन्मयैकरूपदेहधारिणे नमः शिवाय मन्मनोरथावपूर्तिकारिणे नमः शिवाय सन्मनोगताय कामवैरिणे नमः शिवाय यक्षराजबन्धवेदयालवे नमः शिवाय दक्षपाणिशोभिकाञ्चनालवे नमः शिवाय पक्षिराजवाहरुच्छया नमः शिवाय अक्षिफालवेद पूततालवे नमः शिवाय दक्षहस्तनिष्ठजातवेदसे नमः शिवाय अक्षरात्मने न मद्दिडौजसे नमः शिवाय दीक्षितप्रकाशितात्मतेजसे नमः शिवाय उक्ष राजवाहते सताङ्गते नमः शिवाय राजताचलेन्द्रसानुवासिने नमः शिवाय राजमाननित्यमन्दहासिने नमः शिवाय राजकोरकावतं सभासिने नमः शिवाय राजराजमित्रताप्रकाशिने नमः शिवाय दीनमानवालिकामधेनवे नमः शिवाय सूनबाणदाहकृत्कृशानवे नमः शिवाय स्वानुरागभक्तरत्नसानवे नमः शिवाय दानवान्धकारचण्डभानवे नमः शिवाय सर्वमङ्गलाकुचाग्रशायिने नमः शिवाय सर्वदेवतागणातिशायिने नमः शिवाय पूर्वदेवनाशसंविधायिने नमः शिवाय सर्वमन्मनोजभङ्गदायिने नमः शिवाय स्तोकभक्तितोऽपि भक्तपोषिणे नमः शिवाय माकरन्दसारवर्षिभाषिणे नमः शिवाय एकबिल्वदानतोऽपि तोषिणे नमः शिवाय नैकजन्मपापजालशोषिणे नमः शिवाय सर्वजीवरक्षणैकशीलिने नमः शिवाय पार्वतीप्रियाय भक्तपालिने नमः शिवाय दुर्विदग्धदैत्यसैन्यदारिणे नमः शिवाय शर्वरिषधारिणे कपालिने नमः शिवाय पाहि मामुमा मनोज्ञदेहते नमः शिवाय देहि मे वरं सितादृगेहते नमः शिवाय मोहितर्षिकामिनी समूहते नमः शिवाय स्वेहितप्रसन्नकामदोहते नमः शिवाय मङ्गलप्रदाय गोतुरङ्गते नमः शिवाय गङ्गया तरङ्गितोत्तमाङ्गते नमः शिवाय सङ्गरप्रवृत्तवैरिभङ्गते नमः शिवाय अङ्गजारये करे पुरङ्गते नमः शिवाय ईहि तक्षणप्रदानहेतवे नमः शिवाय आहिताग्निपालकोक्षकेतवे नमः शिवाय देहकान्तिधूतरौप्यधातवे नमः शिवाय दुःख पुञ्ज धूमकेतवे नमः शिवाय त्रीनसत्कृपाकटाक्षते नमः शिवाय दक्ष सप्त तन्तुनाश दक्षते नमः शिवाय रुक्षराजभानुपावकाक्षते नमः शिवाय रक्ष मां प्रपन्नमात्र रक्षते नमः शिवाय ण्यङ्कुपाणये शिवङ्कराय ते नमः शिवाय सङ्कटाब्धितीर्णकिङ्करायते नमः शिवाय कङ्कभीषिताभयङ्कराय ते नमः शिवाय पङ्कजाननाय शङ्कराय ते नमः शिवाय कर्मपाशनाशनीलकण्ठते नमः शिवाय शर्मदाय वर्यभस्मकण्ठते नमः शिवाय निर्ममर्षिसेवितोपकण्ठते नमः शिवाय कुर्महे न तीर्णमद्विकुण्ठते नमः शिवाय विष्टपाधिपाय नम्रविष्णवे नमः शिवाय शिष्टविप्रहृद्गुहाचरिष्णवे नमः शिवाय इष्टवस्तु नित्यतुष्टजिष्णवे नमः शिवाय कष्टनाशिनाय लोकजिष्णवे नमः शिवाय अप्रमेय दिव्यसुप्रभावते नमः शिवाय सत्प्रपन्नरक्षणस्वभावते नमः शिवाय स्वप्रकाशनिस्तुलानुभावते नमः शिवाय विप्रडिम्भदशितार्द्रभावते नमः शिवाय सेवकाय मे मृडप्रसीदते नमः शिवाय भावलभ्यतावकप्रसादते नमः शिवाय पावकाक्षदेवपूज्यपादते नमः शिवाय तावकाङ्घ्रिभक्तदत्तमोदते नमः शिवाय भुक्तिमुक्तिदिव्यभोगदायिने नमः शिवाय शक्तिकल्पितप्रपञ्चभागिने नमः शिवाय भक्तसङ्कटापहारयोगिने नमः शिवाय युक्तसन्मनस्सरोजयोगिने नमः शिवाय अन्तकान्तकाय पापहारिणे नमः शिवाय शन्तमाय दन्तिचर्मधारिणे नमः शिवाय सन्तताश्रितव्यधाविदारिणे नमः शिवाय जन्तुजातनित्यसौख्यकारिणे नमः शिवाय शूलिने नमो नमः कपालिने नमः शिवाय पालिने मुण्डमालिने नमः शिवाय लीलिने विशेषरुण्डमालिने नमः शिवाय शीलिने नमः प्रपुण्यशालिने नमः शिवाय नमः शिवाय नमः शिवाय नमः शिवाय नम शिवपञ्चाक्षरमुद्रा चतुष्टदोल्लासपद्यमणिघटिता नक्षत्रमालिकामिह दधदुपकण्ठं नरो भवेत् सोमः इति श्रीशङ्करभगवत्पूज्यपादविरचितं शिवपञ्चाक्षरनक्षत्रमालास्तोत्रम्